नमस्तेभ्यः। लघु सिद्धांत कौमुद्याः अस्मिन् पुनरावृत्ति वर्गे सर्वेषां स्वागतम्। एनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनीये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनीं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीय प्रवेशाय लघु सिद्धांत कौमुदीं। अस्तु, अद्य अष्टाध्यायाः सप्तमाध्यायस्य तृतीयपादस्य पारायणं कुर्मः। वक्तुमिच्छन्ति हस्तमुन्नयन्ति। अखिला भगिनी, अखिला भगिनी, यू कैन स्विच ऑफ योर वीडियो, स्विच ऑन योर माइक। देविकां शिशपादित्वाद् दीर्घसत्र श्रेयसामात् केकेयमित्र युप्रलयानां यादेरियः नव्याभ्यां पदान्ताभ्यां पूर्वौ तूताभ्यामैव मैच द्वारादीनां च न्यग्रोदस्य च केवलस्य न कर्मव्यतिहारे स्वागतादीनां च स्वादेरिणी पदान्तस्यान्यतरस्याम् उत्तरपदस्य अवयवाधृतोः सुसर्वार्धाञ्जनपदस्य दिशो मद्राणां प्राचां ग्रामनगराणां संख्यायाः सव्यत्सरसंख्यस्य च पुनः पठ्यते संख्यायाः संवत्सरसंख्यस्य च वर्षस्य भविष्यति परिमाणान्तस्यां संज्ञाशनयोः जे प्राष्टपदानां प्रोष्टपदानां हृद्भगसिन्द्वन्ते पूर्वपदस्य च अनुशतिकादीनां च देवताद्वन्द्वे च नेन्द्रस्य परस्य दीर्घाच्च वरुणस्य प्राचां नगरान्ते जङ्गलधेनुवलाजान्तस्य विभाषितमुत्तरम् अर्धात् परिमाणस्य पूर्वस्य तु वा नाथः परस्य प्रवाहनस्य दे तत्प्रत्ययस्य च नैः शुचीश्वरक्षेत्रज्ञः कुशलनिपुणानां यथाथयथा पुरयोः पर्यायेण हनस्तोचिन्नलोः अतो युक्चिन्कृतोः नोदात्तोपदेशस्य मान्त्यस्य नाच मेहे नोदात्तोपदेशस्य मान्तस्यानाच मेहे जनिवद्योश्च अर्तिह्रीव्लिरीक्नुयीक्ष्मायातां पुंनौ शाच्चासा
शाच्चास्वाहाव्यावेपां युक् वो विधूनने जुक् लीलोर् लीलोर्नुलुकावन्यतरस्यां स्नेहविपातने धियो हेतु भये शुक् रुपायो वह शदेर स्पायो वह स्पायो वह क्षम्यता स्पायो वह शदेरगतौ धन्यवाद अस्तु धन्यवाद अग्रिमः कोऽपि वदति वदेत् पार्वती भगिनी नमस्ते भगिनी शदेर गतौ तः रुह कोण्यतरस्याम् क्षम्यताम् जानाति वा कण्ठं कुत्र क्षम्यतां जस्ट् अ सेकेण्ड् एकचत्वारिंशत् न स्वायो वः शदेरगतौ तः रुहः पोण्यतरस्यां प्रत्ययस्थात् कात् पूर्वस्यात इदाप्यसुपः न यासयोः उदीचा मातस्थाने यकपूर्वायाः भस्त्रैषा जाज्ञाद्वा स्वानै पूर्वाणामपि अभाषितपुंस्काच्च आदाचार्याणां थस्येकः इसुसुक्तान्तात् कः चजोः कु भिन्न चजोः कु भिन्यतोः ण्यङ्त्वादीनां च को हन्तेर्निन्नेषु अभ्यासाच्च हेरचङ्गि सन्लिटोर्जेः विभाषाचेः न क्वादेः अजिव्रज्योश्च भुजन्युज्जौ पाण्युपतापयोः प्रयाजानुयाजौ यज्ञाङ्गे वञ्चेर्गतौ ओक उचः के ण्य आवश्यके यजयाच रुच प्रवचर्चश्च वचो शब्दसंज्ञायाम् प्रयोज्य नियोज्यौ शक्यार्थे भोज्यं भक्ष्ये घोर्लोपो लेति वा ओतक्ष्यनि कस्याचि लुग्वा दुह दिह लिह गुहामात्मने पदे दन्त्ये क्षमामष्टानां दीर्घश्यनि ष्टिवुक्लमुचमांशिति क्रमः परस्मैपदेषु इषु गमियमां छः पाघ्राध्मास्ताम्नादृश्यर्ति सर्ति शदसदाम् पिब जिघ्रदमतिष्ठमनयच्छपश्य छौषीयसीदाः ज्ञाजनोर्जा प्लावादीनां ह्रस्वः मीनातेर्निगमे मिदेर्गुणः भगिनी धन्यवादः धन्यवादः भगिनी त्रिपुरसुन्दरी काममूर्ति महोदय
एकाशीतिर्निगमे मिदेर्गुणः जुसि च सार्वधातुक आर्धधातुकयोः जाग्रो विच्छिन्नुल् ङित्सु पुगन्त लघु उपदस्य च नाभ्यस्तस्याचिपिति सार्वधातुके भूस्वोर्स्तिगि उतो वृद्धिर्लुकि हलि ऊर्णेतेर्विभाषा ऊर्णोतेर्विभाषा गुणो अपृक्ते तृण इम ब्रवु ईट ब्रुव ब्रुव ईट ब्रुव ईट यंगो वा तुरस्तु श्यामं सार्वधातुके अस्ति सिच तुरुस्तु शम्यम सार्वधातुके अस्ति सिचो पृक्ते बहुलं छन्दसि रुदश्च पञ्चभ्यः अड्गार्ग्य गालवयोः अधः सर्वेषाम् अथो दीर्घो यणि सुपि च बहुवचने झल्येत् ओसि च आङ्गी चापः सम्बुद्धौ च अम्भार्तनद्योर्ह्रस्वः ह्रस्वस्य गुणः जसि च ऋतोङि सर्वनामस्थानयोः ङेर्ङिति आनद्याः घेर्ङिति धेर्निति आन्नद्याः याडापः सर्वनाम्नस्याढ्रस्वश्च विभाषा द्वितीया द्वितीया तृतीयाभ्यां ङेरां नद्यां निभ्यः ईदूद्भ्याम् औत् अच्छगेः आङ्गो नास्त्रियाम् धन्यवादः. अस्तु गत षट्सु अध्यायेषु अजन्त पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्ग शब्दाः तेषां कथं रूपसिद्धिः इत्यादि अंशाः दृष्टाः. अस्मिन् सप्तमाध्याये हलन्तशब्दानां हयवरट् इत्यादि क्रमेण हलन्तशब्दानाम् एकैकशः निष्पत्तिः कथं सिद्ध्यति इति पश्यामः. सप्तमाध्याये हकारान्तशब्दादारभ्य मकारान्त इदं शब्दपर्यन्तं सन्ति शब्दाः, तेषाम् अवलोकनम् एकवार पुनरावर्तनं कुर्मः. आदौ तत्र वयं यथा हयवरट् महेश्वरसूत्रे अजन् अच् समाप्य व्यञ्जनानाम् आरम्भः हकारस्य हकारेण एव आरम्भः भवति. अतः हकार आदौ सो हकारान्तशब्दः दत्तमस्ति. लिह् इति शब्दः तत् वस्तुतः लिह् इति धातुः, धातोः क्विप् प्रत्यये कृते क्विप् प्रत्ययः सर्वापहारी प्रत्ययः इति दृष्टः. सो तत्र ककारः पकारः इत्सम्यकः एरप्रकृतस्य इत्यनेन वकारस्य अपि लोपः भवति तत्र. अतः लिह् लिह् इत्येव प्रातिपदिकं प्राप्यते. लिह् इत्येव हकारान्तं प्रातिपदिकं. तत्र मुख्यं सूत्रमस्ति होढः इति. झलि पदान्ते इति अनुवर्तते. झलि परे अथवा पदान्ते हकारस्य ढकारादेशः भवति इति सूत्रार्थः. अतः लिख् इति अस्ति, लिख्
सु इत्यत्र लिप सु इति भवति तत्र हल्न्यादिना सुलोपः भवति लिह तत्र होढः इत्यनेन तत्र पदान्ते हकारः अस्ति होढः इत्यनेन ढकारादेशः भवति लिड् इति भवति जष्ट्वे कृते लिड् इति भवति तदनन्तरं वैकल्पिकं चत्वं वावसानित्रेण वैकल्पिकचत्वे कृते लिट् इति भवति अतः सुप्रत्यये रूपद्वयं भवति लिड् लिट् इति रूपद्वयम् एतद् इदं सूत्रं होडः इति सूत्रं कुत्र प्रवर्तते पदान्ते प्रवर्तते पदान्ते अथवा जलिपरे अत्र अस्माकं इदानीं सर्वे शब्द शब्दप्रकरणे सर्वत्रापि पदान्तत्वमेव पदान्तत्वम् आश्रित्य एव होडः इति सूत्रं प्रवर्तते लिट् लिड् इति लिहौ लिहः हे लिट् हे लिट् हे लिहौ लिहः इत्यादि भवति अजादिषु प्रत्ययेषु परेषु यत्र टाङि सर्वत्रापि किमपि कार्यं नास्ति एवं केवलं वर्णमेलनमेव हलादिप्रत्ययेषु परेषु तत्र भ्यां भिस् इत्यत्र तत्र लिह् तत्र लिह् प्रातिपदिकस्य स्वादिष्वसर्वनामस्थाने इत्यनेन पदसंज्ञा अस्ति सः पदसं तत्र तत्सूत्रमाश्रित्य पदसंज्ञा भवति सः पदान्ते पदान्तत्वं भवति तत्र अतः होडः झलिपदान्ते पदान्ते इत्यनेन होडः इति सूत्रेण धत्वं भवति लिढ् भ्यामिति जलां जष्ट्वे कृते लिड्भ्यां लिड्भ्यां लिड्भिः इत्यादि भवति लिड्भ्यः लिड्भ्यां लिड्भ्यः इत्यादि तत्र लिह्सु इत्यत्र तत्रापि पदान्तत्वं हलि हलादौ भक्तौ परे पदान्तत्वमस्ति तत्रापि होडः इत्यनेन ढत्वं भवति लिढ् सु जष्ट्वे कृते लिड् सु इति भवति तत्र एकं सूत्रमस्ति डस्ति धूत् इति सूत्रं डस्ति धूट् इत्यनेन तत्र दात् परस्य डकारः अस्ति अग्रे सकारः अस्ति चेत् तत्र सकारस्य विकल्पेन धूट् आगमः वस्तुतः धकारः आगमः भवति लिड् ध् सु इति भवति धृडागमे कृते पुनः चर्त्वे कृते आदौ धकारस्य पुनः डकारस्य चर्त्वे कृते लिट् सु इति भवति धृडागमस्य धृडागमः वैकल्पिकः तस्य अभावे लिट्सु इति रूपद्वयं लिट्सु अपरं रूपं लिट्सु इति भवति अतः लिह् शब्दे प्रमुखः होढः इत्यनेन धत्वं प्राप्यते झलि पदान्ते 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 हकारस्य धत्वं धकारादेशः भवति अग्रिमः शब्दः अस्ति दुः शब्दः तत्र प्रमुखं सूत्रम् अस्ति दादेर्धातोर्घः इति तत्र दकारादिधातुः अस्ति चेत् दकारादेः धातोः हस्य हकारस्य घ दादेर्धातोर्घः इति अस्ति हकारस्य घकारः कख गघ चतुर्थ घकारः आदेशः भवति इति सूत्रार्थः इदं सूत्रं होढः इत्यस्य अपवादत्वेन भवति तत्र सामान्यतः हकारः पदान्ते हकारः अस्ति चेत् ढकारः भवति परन्तु दादेः दकार आदि दकारादिधातुः अस्ति चेत् तत्र हकारस्य घत्वं घकारः भवति इति अतः दुः इति अस्ति तत्र अनेन सूत्रेण दुघ् इति भवति तस्मिन् प्रसंगे अपरम् एकं सूत्रम् अस्ति एकाचो वशो भष् झषन्तस्य स्प्रोः इति तत्र किम् उच्यते एकाच् धात्ववयवः सामान्यतः इदानीम् अस्माकं यत् अस्माकं धातवः ये वयं यान् पश्यामः तत्र सामान्य एकाच् एव एकाच् धातवः एव प्राधान्येन सन्ति अतः धातुः
सह धातुः इति वयं स्वीकुर्मः धात्वव एकाच् धात्ववयवः झषन्तः झष् नाम झ भ झभैङ्घडद झ भ भ ढ ध इत्यादि चतुर्थवर्णः झषन्तः अस्ति चेत् तस्य धात्ववयवस्य बशः बश् नाम ब ग ड ध तृतीयवर्णाः तस्य स्थाने बश बशः स्थाने भष् आदेशः भवति तृतीयवर्णस्य स्थाने चतुर्थवर्णः आदेशः भवति इति सूत्रार्थः अस्ति झषन्तं भवेत् तत्र अन्ते झष् भवति तस्य तस्मिन् अवयवस्य तत्र विद्यमाने बशः बशः भष् भवति कदा भवति निमित्तत्रयम् उक्तमस्ति पदान्ते अथवा से से सकारे परे अथवा द्वे एकाचो भषो भष् झषन्तस्य स्थोः इति अस्ति सकारे परे अथवा द्व द्व इति प्रत्ययः अस्ति द्व द्वे प्रत्यये परे तत्र बशः भष् भवति अतः इदानीं का दुः दुघ् इति अस्ति तत्र अन्ते तत्र झष् अन्तः अस्ति दकारः बष् अस्ति बशः सो दकारस्य भष् आदेशः भवति तृतीयवर्णदकारस्य चतुर्थवर्णः धकारः आदेशः भवति धुघ् इति भवति तदनन्तरं झष्त्वे वैकल्पिके वैकल्पिकचत्वे कृते धुग् धुक् इति भवति सूत्रद्वयस्य साहाय्येन आदौ दादेयधातुर्घः इत्यनेन घत्वं तदनन्तरं भष् भावः भषः भष् भावे कृते तृतीयवर्णस्य चतुर्थवर्णे कृते तदनन्तरं सामान्यतः जस्त्वे चर्त्वे कृते धुक् धुग् इति रूपद्वयं भवति दुहौ दुहः अजादिप्रत्ययेषु सामान्य वर्णमेलनं तत्र भ्यां भि तत्रापि समानरीत्या घत्वं तदनन्तरं भष् भावः जस्त्वम् इत्यादि एतानि कार्याणि कृत्वा तत्र धुग्भ्याम् इति भवति धुग्भ्यां धुग्भिः धुग्भ्यः इत्यादि तत्र दुः सु इत्यत्र तत्रापि धुक् इति भवति धुक् सु षत्वे कृते धुक्षु इति भवति तत्र दादेधातोर्घः इत्यनेन घत्वं पुनः भष् भावः दृह् शब्दः दृह् शब्दस्य विशिष्टं सूत्रम् अस्ति तत्र दृह् मुह् चत्वारः शब्दाः सन्ति वा दृह् मुह् श्नुः श्निहाम् इत्यनेन तत्र पूर्वतनसूत्रात् तत्र घः इति अनुवर्तते अनेन सूत्रेण दृह् मुह् एतेषां शब्दानां विकल्पेन घत्वं घकारादेशः भवति इति सूत्रार्थः घकारादेश अभावे तत्र सामान्यतः उत्सर्गसूत्रमस्ति होडः इति होडः इत्यनेन धत्वं भवति अतः वादृह मुहश्नुः श्निहा इत्यनेन सूत्रेण विकल्पेन घत्वम् अन्यस्मिन् पक्षे धत्वं भवति दृह् शब्दे प्राप्तविभाषा अस्ति ततः वस्तुतः दकारादिधातुः अस्ति दादेर्धातोर्घः इत्यनेनैव घत्वं भवति परन्तु अनेन सूत्रेण विकल्प्यते अतः दृह् शब्दे घत्वं प्राप्तविभाषा अस्ति सः दृह् इति भवति तत्र दृघ् घत्वपक्षे किं भवति दृघ् इति भवति तदनन्तरम् एकाचो भषो भष् तस्य तेन सूत्रेण घत्वे कृते दृघ् इति दृघ् इति भवति तदनन्तरं जष्त्वे चर्त्वे कृते धृक् धृग् इति भवति घत्व अभावे धत्वं भवति तत्रापि दृढ् इति स्थिते तत्रापि भष्भावः जष्त्वं चर्त्वम् इत्यादि कृते इत्यादि कृत्वा धृट् धृड् इत्यादि
इति चत्वारि रूपाणि भवन्ति घत्वं कृत्वा घत्व घत्वे कृते रूपद्वयं धत्वे कृते रूपद्वयं सिद्ध्यति एवं सम्बुद्धौ समानरीत्या हलादौ विभक्तौ परे अपि एवं समानं सो घत्वं तदनन्तरं हष् भावः तत्र जष्त्वं केवलं जष्त्वमेव अत्र यतोहि चर्त्वम् अस्ति खर् वर्णः नास्ति अतः जष्ट्वे कृते धृग्भ्यां दृग्भ्यां सो घत्वपक्षे एकं रूपं धत्वपक्षे एकं रूपं धृग्भ्यां दृग्भ्याम् इत्यादि रूपाणि सुप्रत्यये धृक्षु घत्वपक्षे तत्र घकारः भवति पुनः चर्त्वे कृते धृक्षु इति धत्वपक्षे धकारादेशं कृत्वा जष्ट्वे कृते तत्र दसि धुट् इत्यनेन धृडागमः विकल्पेन भवति अतः तत्र धृडागमपक्षे धृटुत्सु तत्र चत्वे कृते धृटुत्सु इति अभातस्य अभावे धृक्सु इति तत्र रूपत्रयं भवति एवमेव मुहुशब्दः अस्ति तत्र तत्रैव सूत्रे निर्दिष्टमस्ति मुहुशब्दस्यापि घत्वं घत्वं भवति घत्वाभावे घत्वं भवति तत्र एकाचोभशोभस् इत्यस्य प्रसक्तिः नास्ति अतः तत्र तस्य प्रसक्तिः नास्ति अन्यानि कार्याणि भवन्ति यतोहि तत्र बश् नास्ति अतः तत् भष् भावस्य तत् कार्यं न भवति अन्यथा धत्वं धत्वं तत् उभयमपि प्रवर्तते श्नुः वा दृहमुह श्नुः श्निहाम् इति अस्ति श्नुः धातु श्नुः प्राशब्दः अस्ति श्नुः श्निः अत्र उभयत्रापि एकं सूत्रमस्ति धात्वादेशस्तः इति यदा धातु धातोः आदि आदौ षकारः उपदेश औपदेशिक रूपम् इति वदामः षकारः अस्ति चेत् षकारस्य सकार आदेशः भवति इति उच्यते अतः तत् कार्यम् अनैमित्तिकं कार्यम् इति आदौ एव कुर्मः स्नुः इति अस्ति तत्र षकारस्य स्थाने सकारं कुर्मः स्नुः इति भवति स्नुः स्निह इति भवति तदनन्तरम् अनेन सूत्रेण धत्वं घत्वं धत्वं सुभयं कृत्वा समानरीत्या स्नुघ् स्नुक् स्नुग् एवं स्नुट् स्नुड् स्नुट् इत्यादि सुप्रत्यये चत्वारि रूपाणि भ्यां भित् इत्यत्र रूपद्वयं सुप् सुप्रत्यये परे तत्र रूपत्रयं भवति समानरीत्या भवति तत्रापि भष्भाव एकाचो भषो भष् इत्यस्य इत्यनेन भष्भावस्य प्रसक्तिः नास्ति तावदेव तावानेव भेदः अग्रिमः शब्दः अस्ति विश्ववाह् इति शब्दः तत्र प्रथमा द्वितीया विभक्तौ समानरीत्या लिह् यथा लिह् शब्दे दृष्टं तथैव होडः जष्त्वं चर्त्वं कृत्वा विश्ववाट् विश्ववाड् इत्यादि कार्याणि भवन्ति तत्र भसंज्ञायां विशिष्टं कार्यमस्ति वाह् विश्ववाह् इति अस्ति विश्ववाह् शस् तत्र वाह् ऊठ् इति सूत्रमस्ति तत्र भस्य वाहः यत्र भसंज्ञा अस्ति भसंज्ञा युक्तस्य वाह् शब्दस्य ऊठ् इति सम्प्रसारणं विहितमस्ति ऊठ् इति सामान्यतः सम्प्रसारणम् इत्युक्ते किं भवति ईगणसम्प्रसारणं य र ल व इत्यस्य ई ऊर् इति भवति तत्र विशेषेण वकारस्य ऊकारः सम्प्रसारणम् इति विशिष्य
निर्दिष्टमस्ति वाह ऊट् इति अतः विश्व वाह तत्र वाह इत्यस्य वकारस्य ऊकारः संप्रसारणं भवति विश्व विश्व ऊ ऊह् इति भवति ऊ आह् वस्तुतः ऊ आह् इति भवति आह् षत् संप्रसारणात् चैतन्य पूर्वरूपे कृते विश्व ऊह् अस्ति इति ऊट् इति निर्दिष्टस्य कः किं प्रयोजनम् इत्युक्ते एत्येधत्यूट्सु इति सूत्रमस्ति अत्र ऊट् परे वृद्धिः विधीयते तदर्थमेव विशिष्य तत्र ऊट् इति निर्दिष्टमस्ति एत्येधत्यूट्सु इति सूत्रेण वृद्धिः तत्र भवति विश्व ऊह् अत्र वृद्धौ वृद्धौ कृतायां विश्वौहः इति भवति सर्वत्रापि अजादिप्रत्ययेषु समानरीत्या वाह ऊट् इत्यत्र इत्यनेन ऊकारः सम्प्रसारणं भवति पूर्वरूपं तदनन्तरं एत्येधत्यूट्सु इत्यनेन वृद्धौ वृद्धिं वृद्धिः कृत्वा तत्र औकारः भवति सर्वत्र विश्वौहा विश्वौहे विश्वौहः अजाद् घसंज्ञा यत्र अस्ति वस्तुतः अजादिप्रत्ययाः यत्र सन्ति तत्र एतानि कार्याणि समानरीत्या भवन्ति हलादिप्रत्ययेषु धत्वं जष्त्वं तावदेव सुप्रत्यये विश्ववाट्सु तत्र दुरागमं कृत्वा विश्ववाट्सु विश्ववाट्सु इति अग्रिमः शब्दः अस्ति अनडुः शब्दः तत्र विशेषतः सूत्रमस्ति चतुर अनडुः आमुदातः इति क्षम्यता किमुच्यते सर्वनामस्थाने चतुर् शब्दस्य एवमेव अनडुः शब्दस्य चतुर अनडुः आम् आम् इति आगमः भवति इति सामान्यतः सर्वनामस्थाने तत् सूत्रमस्ति एवं सावरडुहः इति सौ परे अनडुः शब्दस्य नुमागमः इति विशिष्य सौ सुप्रत्ययस्य तत् सूत्रमिहितमस्ति अतः एवं सावरडुहः तदेव अपवादः इति भासेत अतः नुमागमः नुमागमः भवति इति परन्तु वस्तु शब्दे आमागमः नुमागमः उभयमपि अस्ति अतः एवं तत्र विप्रतिशे किं तत्र बाध्यबाधकभावः इति भाति तत्र सावनुगुहः इति सूत्रे तत्र आत् आत् अवर्णात् इति तत्र अनुवर्तते अतः आकारस्य आकारस्य अपेक्षा अस्ति अतः चतुरनडुः आमुदातः इति आदौ आम् आगमम् आदौ क्रियते अतः अनडु अनडुः इत्यत्र अनडु आह् आह् इति क्रियाः इति क्रियते आदौ आमागमः तदनन्तरं नुमागमः क्रियते सुप्रत्यये परे नुमागमः क्रियते अनडु आन् ह् स् इति भवति तत्र सुलोपः भवति तदनन्तरं संयोगान्तस्य लोपः इति तत्र हकारस्य लोपः भवति अनड्वान् इति भवति अन्यत्र सर्वनामस्थानप्रत्ययेषु आम् आगमः चतुर अनडुः आम् उदात्तः इत्यनेन आम् आगमः भवति आम् आगमे कृते अनड्वाहौ अनड्वाहः अनड्वाहम् अनड्वाहौ इति भवति सम्बुद्धौ अम् सम्बुद्धौ इति तत्र सूत्रेण अमागमः विद्यते सम्बुद्धौ विशिष्य अनडुः शब्दस्य अमागमः विधीयते हे अनड्वन् तत्र अनडु अह् इति भवति
सुलोपे कृते हकारस्य लोपे कृते हे अनड्वन् इति भवति. अनडुहा अजादि प्रत्ययेषु किमपि कार्यं नास्ति. हलादि प्रत्ययेषु सूत्रमस्ति वसु स्रंसु ध्वंसु अनडुहां दह इति पदान्ते. पदान्ते एतेषां वसु स्रंसु इत्यादि शब्दानां एवम् अनडुः शब्दस्य अनडुः शब्दस्य हकारस्य दकारादेशः भवति इति. अनेन हकारस्य दकारः भवति अनडुद्भ्याम् अनडुद्भ्यः इत्यादि सर्वत्र अनडुद् दकारः भवति. सुप्रत्यये परे अपि अनडुत्सु दकारः भवति छर्त्वे कृते अनडुत्सु इति भवति. सुप्रत्यये अत्र अनडुः शब्दे सुप्रत्यये आदौ आम् आगमः विधीयते तदनन्तरं नुमागमः उभयमपि आमागमः नुमागमः उभयमपि भवति. रूपं तु अनड्वान् इति सिद्ध्यति. तुरासाह शब्दः अस्ति. तत्र तुरा आदौ धत्वे होडः इत्यनेन धत्वे कृते एकं सूत्रमस्ति सहे साडस्थः इति. तत्र किम् उच्यते साड् रूपः. तत्र साड् इति यत्र रूपं भवति तादृशसकारस्य मूर्धन्यादेशः भवति इति. मूर्धन्य सकारस्य मूर्धन्यः षकारः भवति. सः साड् इति तत्र धत्वे पुनः जष्त्वे कृते तत्र षत्वं विधीयते तुराषाड् इति भवति. तुराषाड् तुराषात् इति. एवमेव साड् इति रूपं कदा सिद्ध्यति यत्र वयं धत्वं पुनः डत्वं कुर्मः. इत्युक्ते किं पदान्ते. पदान्ते तत्र धत्वम् एवं जष्ट्वे कृते तत्र साड् इति भवति. तत्र तेषु स्थलेषु मूर्धन्यादेशः भवति. तत्र हलादिप्रत्ययेषु तुराषाढ्यां तुराषाढिः इत्यादि सुप्रत्यये तुराषाट्सु तत्र धृडागमे कृते रूपद्वयं भवति. अजादौ प्रत्यये परे सामान्य केवलं वर्णमेलनमेव. अतः पदान्ते हलादौ प्रत्यये परे तत्र धत्वे जष्ट्वे कृत्वा तदनन्तरं मूर्धन्यादेशः भवति तुराषाट् तुराषाढ्याम् इत्यादि भवति. सुदिव् शब्दः वकारान्त शब्दः. तत्र दिव औत् इति सूत्रमस्ति. सौ इति अनुवर्तते. सुप्रत्यये परे दिवशब्दस्य औकारादेशः भवति. सुदिव इति स्थिते तत्र औकारादेशे कृत्वा सुदिव् औ इति भवति. सुद्यौः सु अन्यत्र समा सुदिवौ सुदिवः इत्यादि भवति. हलादि हला पदान्ते किं भवति दिव उत् इति सूत्रमस्ति. तत्र दिवः वकारस्य उकारादेशः भवति. सुदी ऊभ्यां तत्र सुद्युभ्यां सुद्युभिः इत्यादि भवति. तत्र सौपरे दिवशब्दस्य औकारादेशः. पदान्ते हलादो प्रत्यये परे तत्र दिवशब्दस्य वकारस्य उकारादेशः भवति. तदेव भेदः. चतुर्शब्दः रेफान्तशब्दः चतुर्शब्दः. इदानीमेव दृष्टवन्तः चतुरनडुः रामोदातः इति. चतुर्शब्दस्यापि सर्वनामस्थाने परे आम् इति आगमः विधीयते. चतुर् जस् जस् प्रत्यये तत्र आम् आगमे कृते यणादेशे कृते चत्वारः चतुरः चतुर्भिः इत्यादि. चतुर् आम् इत्यत्र षट्चतुर्भ्यश्च इति सूत्रेण तत्र नूडागमः भवति. चतुर् नाम इति भवति. तत्र
द्वित्वमपि भवति चतुर्णाम् इति. चतुर्सु इत्येतत् चतुर्षु, तत्र रोसुपि इति नियमात् न विसर्गः, तत्र यद्यपि रेफा अस्ति तत्र रोः एव सुपि परे रोः एव विसर्गः इति नियमात् तत्र रेफस्य विसर्गः न भवति, चतुर्षु इत्येव भवति. अग्रिमशब्दः मकारान्तशब्दः प्रशाम् इति शब्दः. तत्र मोनो धातोः इति सूत्रमस्ति पदान्ते. पदान्ते धातोः मकारस्य नकारादेशः भवति. अतः पूर्वं यथा दृष्टं तथा अत्रापि हलादिप्रत्ययेषु पदान्ते हलादिप्रत्ययेषु पदेषु मकारस्य नकारादेशः भवति. प्रशान् एवं प्रशान्भ्यां प्रशान्भिः इत्यादि सुप्रत्यये सुप् सुपि तत्र प्रशांसु इति स्थिते नश्च इत्यन्यथा दस्तीधु दृष्टवन्तः दकार दात् परस्य सस्य दृढागमः इति एवं नकारात् परस्यापि समानरीत्या भवति दृढागमः भवति प्रशान्धिस् तत्र चर्ते कृते रूपद्वयं सिद्ध्यति नश्च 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 इत्यनेन विकल्पेन दृढागमः. अत्र किं शब्दः, किं शब्दे किमः कः इति, तत्र किम् इति शब्दस्य तत्र सर्वादेशः भवति क इति भवति. कः कः कौ के इत्यादि भवन्ति सर्वत्रापि. किम् इति तत्र यदस्ति तत्र क इति अनेकात्वा तत्र क इति आदेशः भवति. तदनन्तरं सामान्यकार्याणि भवन्ति सर्वनामकार्याणि. सो क जस् यसः श्री आदेशे कृते क इति इ पुनः गुण गुणे कृते के इति भवति. सर्वनाम सम्यामाश्रित्य कार्याणि भवन्ति एवं सामान्यकार्याणि अपि कस्मै कस्मात् इत्यादि भवन्ति. रिमशब्दः इदं शब्दः. इदं शब्दः अपि तत्र सर्वादिगणे विद्यते. इदमदस् एकद्वि इदमदस् इति तत्र विद्यते. सुप्रत्यये किं भवति इदमो मह. सो आदौ इदं सु तत्र सुप्रत्यये इदमो मह इत्यनेन इदमः मकारस्य मकारः मकारादेशः एव विधीयते. किमर्थम् इत्युक्ते त्यदादि तत् वस्तुतः अयं त्यदादिगणे अस्ति. त्यदादिना मह इत्यनेन अकारादेशस्य सम्भवः अस्ति. तस्य बाधनार्थम् इदमो मह इति मकारस्य मकारः एव विद्यते. इदम् इति भवति. तदनन्तरम् इदोय् पुंसि इति सूत्रेण इदं शब्दस्य इदः सुप्रत्यये तदपि सौ एव सुप्रत्यये इदमः इदः अय इति आदेशः भवति. अतः अय अम् इति स्थिते अत्र अयम् इति भवति सुप्रत्यये. प्रथमा एव औ जस् इत्यत्र तत्र तत्र सर्वत्रापि त्यदादिना मह इत्यस्य सुप्रत्यये एव त्यदादिना मह इत्यस्य बाधां कृत्वा इदमो मह इति भवति. अन्यत्र सर्वत्र त्यदादिना मह इति तस्य
तस्य उपयोग तस्य विधिः सर्वत्र भवति इदम् औति स्थिते तत्र त्यदादीना मह इत्यनेन इद अ इति भवति इद अ औ अतो गुणे इत्यनेन तत्र इद इति भवति पररूपम् इद औ दश्च इति सूत्रमस्ति दश्च इत्यनेन समान्तः विभक्तौ इत्येव निर्दिश्यते इदमः इदः दकारस्य मकारादेशः भवति यत्र इदम् इति अस्ति तत्र दकारस्य मकारादेशः भवति इम औ तत्र इमौ इमे इमम् इमौ इमान् प्रथमा द्वितीया उभय प्रत्य विभक्तिद्वये अपि तत्र दकारस्य दश्च इति सूत्रेण दकारस्य मकारादेशः भवति तदनन्तरं तृतीया विभक्तौ तत्र इदं ता तत्र सूत्रमस्ति अनाप्यकः इति तत्र इदम् आपि विभक्तौ आप् नाम तत्र आ ता प्रत्ययस्यैव आ इति निर्देशः क्रियते तृतीयारभ्य सप्तमी बहुवचनपर्यन्तं तत्र अकः इत्यस्ति अककारस्य अक ककार रहितस्य इदमः तत्र अन इति आदेशः भवति इति निर्दिश्यते तत्र इद तस्य स्थाने अन इति आदेशः क्रियते अन एवं तत्र टाङ् अस्ति इन इन आदेशः टा प्रत्ययस्य इन आदेशः इत्युक्ते अन इन इति भवति अनेन इति भवति तृतीया द्विवचने तद् हलादिप्रत्ययः सन्ति तत्र सूत्रमस्ति हलिलोपः इति इदमः इदः इद् इत्यस्य आदौ त्यदादिनामः इत्यनेन अकारादेशं कुर्मः अतो गुणे इति तत्र पररूपं कृत्वा तदनन्तरं हलिलोपः तत्र हलादौ विभक्तौ परे इदमः इदः लोपः भवति इद् इद् इति यः भागः अस्ति तस्य लोपः भवति सर्वत्रापि यत्र यत्र हलादिप्रत्ययाः सन्ति तत्र इदः लोपः भवति सः अ इत्येव शिष्यते अभ्यां त्रिसुपि चैतन्य आभ्यां एभिः इति भवति तत्र एभिः अत्र तत्रापि अ इति अस्ति अभिस् इति अस्ति अतोभिस् ऐस् इत्यस्य प्राप्तिः अस्ति परन्तु नेदम् अदसो रकोः इति तत्र निषेधः अस्ति तत्र भिसः ऐस् आदेशः न भवति अतः एभिः चतुर्थी तत्र सर्वत्रापि आदौ प्रत्य आदेशः विधीयते नेः तत्र सर्वनाम्न स्मै इत्यनेन स्मय स्मै आदेशं कृत्वा तदानीं तत्र हलाद् विकंस हलादिप्रत्यय अतः हलिलोपः इत्यनेन इदः लोपः भवति अ इति भवति अस्मै आभ्याम् एभ्यः अस्मात् स्मात् तत्रापि पञ्चमी सप्तमी उभयत्रापि मास्मिन् आदेशं कुर्मः तदा हलादिप्रत्ययः भवति तदाश्रित्य हलिलोपः इत्यनेन तत्र लोपं कुर्मः इदः इदं शब्दस्य इदः लोपं कुर्मः अ इति शिष्यते अस्मात् अस्मात् आभ्याम् एभ्यः अस्य ओस् प्रत्यये ओस् इस् अजादिप्रत्ययः अस्ति अतः हलिलोपः इति उक्तत्वात् हलादौ प्रत्यये परि हलिलोपः इत्यनेन लोपं कुर्मः अजादौ प्रत्यय विभक्तौ परे अनाप्यकः इत्यनेन इदम् इद इद इत्यस्य अन इति अन् इति आदेशं कुर्मः अन ओस्तत्र एतं कृत्वा अनयोः अनयोः इति येषाम् अस्मिन् अनयोः एषु इति तत्र इतोपि एकः अंशः अस्ति द्वितीया टौ स्वेनः इति सूत्रेण तत्र अन्वादेशे इति उक्तमस्ति अन्वादेशः नाम एकस्य व्यक्तेः वा अंशस्य एकवारं उल्लेखनं कृत्वा तस्यैव अंशस्य द्वितीयवारम् अथवा तृतीयवारं पुनरेकवारं यदा तस्य उल्लेखः क्रियते तदेव अन्वादेशः इति उच्यते
तादृश संदर्भे द्वितीया नाम द्वितीया विभक्तिः ता ता प्रतृतीया एकवचनम् एवं उस एतेषु स्थलेषु इदं शब्दस्य एन इति आदेशः भवति इति अतः एनम् तत्र एन इति भवति एनौ एनान् एनेन एनयोः एनयोः इति द्वितीयं नाम वैकल्पिकम् इति नास्ति प्रथमवारं तस्य प्रयोगः क्रियते चेत् इमम् इमौ इमान् इति भवति द्वितीयवारम् अथवा तृतीयवारं तादृशसन्दर्भे एन आदेशयुक्तमेव रूपं तस्यैव प्रयोगः करणीयः अन्वादेशे एनम् एनौ एनान् एनेन एनयोः इति रूपं भवति अस्तु सप्तमाध्यायस्य अवलोकनम् एकः कृतम् इदानीम् अभ्यासान् कुर्मः सप्तमाध्यायस्य अभ्यासाः ये वक्त मिच्छन्ति हस्तमुन्नयन्तु दीपा भगिनी राम राम नमस्कारः नमस्ते इदं आ इदं आ इति सौज समौटिक सूत्रेण तृतीया एकवचन विवक्षायां इद अ आ त्यदादीनाम् अह इत्यनेन अकारादेशः इद आ अतो गुणे इति पररूपम् एकादेशः इद इन टा नसिंहसाम् इनात्स्याः इति इनादेशः अन इन अनाप्यकः इति अन् आदेशः अनेन इति आद्गुणः इति गुणः अतः अनेन इति एकं रूपम् अन्वादेशे द्वितीया टौ स्वेनः इति एनादेशः भवति एन इन तत्र पुनः टामसिंहसामिनाद्याः इत्यनेन इनादेशः आद्गुणः इत्यनेन गुणः एनेन इति भवति धन्यवादः इति अकारादेशः अतो पररूपं ता प्रत्ययस्य इनादेशं कृत्वा अनाप्यकः इत्यनेन इदम् इदः अन् आदेशः भवति अन इन गुणे कृते अनेन अन्वादेशे इदमः इदम् इति शब्दस्य एन इति आदेशः भवति एनेन अनेन एनेन इति भवति चित्रा भगिनी नमस्ते भगिनि कामधुः बिस् सौजसमूह इति तृतीया बहुवचनविवक्षायां बिस् प्रत्यये परे दादेर्धातोर्घः इति पदान्तहकारस्य घकार आदेशे कृते कामधुघ् बिस् इति स्थिते एकाचो भषो भष् झषन्तस्य धोः इत्यनेन धकारस्य धकारादेशे कृते काम धुग् भिस् इति भवति पुनः झलां झषोन्ति इति झष्ट्वे कृते काम धुग् भिस् ऋत्वे विसर्गे काम धुग्भिः इति रूपं काम धुग्भिः समीचीनं धन्यवादः आदौ घत्वं तदनन्तरं भष् भावः धुग् भवति जष्ट्वे कृते पुनः रूपविसर्गं कृत्वा कामधुग्भिः इति भवति उमा भगिनी
नमस्ते भगिनी किमा जस किमजस सौजसमोट इत्यनेन प्रथम बहुवचन विवक्षायां जस प्रत्यये परे किमकः इत्यनेन क आदेशः भवति का अस इति स्थिते जशस शी इत्यनेन शी आदेशः इत लोपानन्तरं क ई इति स्थिते आद्गुणः इत्यनेन के भवति के भवति आद्गुण पूर्वपरयोः एक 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 ये पूर्वपरयोः एकादेश एकारः किमः कः इत्यनेन क आदेशः जसश्री इत्यनेन श्री जसः श्री आदेशः तत्र गुणे कृते के इति भवति मैथिली भगिनी मैथिली रामस्वामी नमस्ते भगिनी तुरा सा योगाभ्यास बोधः इत्यनेन हकारस्य ढकारादेशः भवति तुरा साड् भ्यस् जलं जशन्ति इत्यनेन जष्ट्वं भवति ढकारस्य तुरा साड् भ्यस् सहे साडः सह इत्यनेन सकारस्य मूर्धन्य शकारादेशः भवति तुरा षाड् भ्यस् ऋत्वे विसर्गे तुरा षाड् भ्यः भवति अन्तिमरूपम् धन्यवादः होडः धत्वं तदनन्तरं साड् रूपः अस्ति सः मूर्धन्य आदेशः तुरा षाड् षाड् इति भवति तुरा षाड्भ्यः धत्वं पुनः जष्ट्वे कृते तदनन्तरं षत्वं तुरा षाड्भ्यः सुधा सुधा श्रीकांत सुधा भगिनी श्रूयते वा श्रूयते भगिनी अनडु प्लस सु अत्र सौजसमोट् इत्यनेन सौजसमोट् इत्यनेन सु प्रत्ययस्य योजनं भवति तदनन्तरम् अनुबन्धने लोपे कृते अनडुक् प्लस् इति अवशिष्यते तदनन्तरं चतुरनडुहोरामुदात्तः अनेन सर्वनामस्थाने परे आम् इति आगमः भवति अनडु प्लस् आह् प्लस् स् तदनन्तरं सावनडुहः इति सुप्रत्यये परे अनडु इत्यस्य अङ्गस्य अवर्णात् परः नुमागमः अयं वर्णः आम् आगमे कृते एव प्रवर्तते आच्छीर्वद्योर्नुम् अस्मात् आत् इति अनुवर्तते अनडु आन् स इति तदनन्तरं इत्र अत्र इकोयरचि अनेन अनड् वा न् ह स सो अनड् वाल् ह स अत्र इको यणचि इति यणादेशे कृते उकारस्य वकारादेशः भवति अनन्तरम् अनड्वाल् ह स इति भवति हल्न्याभ्यो दीर्घात् श्रुतिस्य पक्तं हल् अनेन सुलोपः भवति अनड्वाल् प्लस् ह तदनन्तरं संयोगान्तस्य लोपः अनेन हकारस्य अपि लोपः भवति अनड्वान् इति भवति अत्र नलोपः प्रातिपदिकान्तस्य इति यत् पदमस्ति तत् न प्रवर्तते बिकास् आफ् असिद्धत्व आदौ आम् आगमः भवति तदनन्तरं चतुरनडुः आम् उदात्तः इत्यनेन आम् आगमः सावनडुः इत्यनेन नुमागमः भवति तदनन्तरं तत्र इकोनचि अनडु अनड् वन् इति भवति सुलोपः हकारस्य लोपः अनड्वान् इति अन्तिमं रूपं सिद्ध्यति अनड्वान् इति
मैथिली भगिनी मैथिली यस नमस्ते भगिनी इदं शस्त द्वितीय भक्ति बहुवचन कक्षायां तदागीना मह इति अत्वं भवति इद इद अ अस अतो गुणे इति पररूपं इद अस दश्च इति दस्य मह इम अस प्रथमयोः पूर्व सवर्ण दीर्घः इति इमास तस्मा शसो न पुंसि इति इमान अन्वा देशे इद एना देशे भवति तदादि नमः अत्वं अतो गुणे इति पररूपं प्रथमयोः पूर्व सवर्ण इति एनास तस्मा शसो न पुंसि इति एनान वस्तुतः अन्वादेशे इदम् इदमः एव येन इट इज सिटिंग डायरेक्टली इदम् इज डायरेक्टली रिप्लेस्ड बाय येन आई थिंक इत्र साक्षात् एव येन इति आदेशः साक्षात् भवति इति मन्ये आई जस्ट एनीवे चेक विद भवति येन आदेशे येन अस अनन्तरं इदादि नामः इत्यत्वं येन आ अस तत्र तत्र तादृशं सोपानं न भवति इदम् येनादेशः साक्षात् इदमः येन इति आदेशः भवति अनन्तरं तदादि नामः आवश्यकं वा न वा नास्ति नास्ति येनान् एव येन अस्ति इति भवति तद् अनन्तरं पूर्वसवर्णदीर्घः तस्मात् च सुवर्णपुंसि इत्यनेन अत्वं भवति येनास् येनान् येनान् धन्यवादः भगिनि दीपा भगिनि चतुर्थी एकवचन विवक्षायां ए इति प्रत्ययः अनुबन्धरूपे कृते ए इति अवशिष्यते इद अ ए त्यदादीनामः इति अकारादेशः इद ए अतो गुणे इति पररूपम् इद स्मै इति भवति सर्वनाम्नस्मै इति स्मायादेशः अस्मै इति भवति हलिलोपः इति सूत्रात् इदमः इदः लोपः भवति अस्मै इति अन्तिमं अस्मै हलिलोपः इत्यनेन तत्र इदः लोपः भवति अ इति अस्मै अस्तु धन्यवादः धन्यवादः पार्वती भगिनी नमस्ते भगिनी स्नेह सुप् सौजसमोषष्टाभ्याम् इति सूत्रेण सप्तमी एकवचन विवक्षायां सुप्रत्ययः भवति तदनन्तरं हलन्त्यं तथा तस्य लोपः इति संज्ञा लोपं कृत्वा स्नेह सु इति भवति वा दृह मुह स्नुह स्निह्वा स्निहाम् इत्यनेन स्निघ् सु इति भवति पदान्तहकारस्य विकल्पेन घकारः भवति तदनन्तरं जष्ट्वं कृते स्निग् सु इति भवति आदेशप्रत्ययोः इत्यनेन शत्वं कृत्वा स्निग् शु शु इति भवति खरीच इत्यनेन स्निक् शु भवति अन्तिमरूपं स्निक्षु प्रथमं रूपम् अस्ति गत्वा भावे स्निग् स्निघ् स्निह प्लस्सु इति होडः इत्यनेन पदान्तहकारस्य ढकारादेशः भवति स्निड् सु इति जलां जषोन्ते इत्यनेन जष्टुं कृते भवति तदनन्तरं धस्ति दुत् इति दुडागमः विकल्पेन भवति अतः स्निड् धू सु इति भवति खरीच इत्यनेन स्निड् तु सु इति भवति खरीच पुनः खरीच इत्यनेन डकारस्य चर्तुं कृत्वा स्निट् सु इति भवति दृढागमपक्षे स्निट् सु इति भवति द्वितीयं रूपं तदनन्तरं दृढागम अभावपक्षे स्निड् सु खरीच इत्यनेन स्निट् सु इति भवति स्निट् सु तो स्निट् स्निक्षु स्निट् सु स्निट् सु इति त्रयः रूपं त्रीणि रूपाणि समीचीनम्
बहुत समीचीनं धन्यवादः सादौ शकारस्य सकारं कुर्मः धात्वादेशः सहाय्य सकारं कुर्मः स्निह सु इति वा द्रुह मुह श्नुह श्लिह इत्यनेन विकल्पेन घत्वं सो घत्वं कृत्वा तदनन्तरं चर्त्वे कृते षत्वं चर्त्वे कृते स्निक्षु इति घत्व अभावे धत्वं पुनः जष्ट्वे कृते धुडागमः विकल्पेन धुडागमः धुडागमपक्षे धुडागम अभावे रूपद्वयं रूपत्रयम् आहत्य स्निक्षु स्निर्तित्सु स्निक्षु इति रूपद्वयम् ज्योति भगिनी नमस्ते भगिनी विश्ववाह ngasi हकारांतः पुल्लिङ्गः विश्ववाह शब्दस्य पञ्चमी विभक्ति एकवचनम् अत्र विश्ववाह अत्र विश्व व आह इति कर्त्वा अनन्तरं वाह ऊट् इति सम्प्रसारणम् अत्र वकारस्य स्थाने उ इति आगच्छति अत्र विश्व उ आह अस् अनन्तरं सम्प्रसारणाच्च इति पूर्वरूपम् विश्व उ ह अस् अनन्तरम् एत्येतत्युट्सु इति वृद्धौ कृत्वा विश्वौः अस् विश्वौहस् ऋत्वे विसर्गे विश्वौहः इति रूपं प्राप्नोति सो वाह ऊट्येन वकारस्य ऊकारः सम्प्रसारणं सम्प्रसारणे कृते पूर्वरूपं विश्व ऊह अस् एत्येतत्युट्सु इत्यनेन वृद्धिः विश्वौ औकारः विश्वौहस् विश्वौह विश्वौहः इति भवति चित्रा भगिनी इदं सु सोजसमूट् इति प्रथमविभक्ति एकवचनकक्षायां सुप्रत्यये परे इत्सम्यकलोपानन्तरम् इदं सु इदमो मह इति मस्य मह अतः इदं मकारस्य मकारेः एव आदेशः इदं सु इदोय् पुंसि इति इदमः इदः ऐ इति आदेशः ऐ अंस् इति भवति अन्याभ्यो दीर्घाक्षरस्य प्रथम हल् इत्यनेन सुलोपे कृते अयम् इति रूपम् समीचीनम् इदमो इदमो मह इत्यनेन इदम मकारस्य मकारः तदाद्यत्व अपवादः स्वतः इदम् इति अस्ति इदोय् पुंसि औ प्रत्यये परे इदमः इदः अय अय इति आदेशः भवति अय अम्स् सुलोपं कृत्वा अयम् अयम् इति भवति अभ्यासः समाप्तः प्रश्नः केपि सन्ति चेत् भगिनि अद्यतन अभ्यासः कुत्र लभ्यते भगिनि पूर्वतनपाठात् एव स्वीकृतं वा टेलिग्राम् मध्ये टेलिग्राम् ग्रूप् अस्ति किल तत्र अहं स्थापितवती तत्र तस्मिन् गणे न अस्मि अहं तस्मात् गणे स्थापितवती वस्तुतः सौम्या भगिनी इदानीम् अस्मिन् सप्ताहे तत्र व्योमा मध्ये बोर्ड् मीटिङ्ग् अस्ति इति उक्तवती अतः तस्याः किञ्चित् बहु व्यस्ता अस्ति बोर्ड् मीटिङ्ग्स् किञ्चित् व्यस्ता अस्ति सा अतः अहं तां प्रेषितवती तत्र कोर्स् पेज् मध्ये अप्लोड् भविष्यति इतोपि टु त्री डेस् चतुर्थः अभ्यासः पर्यन्तमेव दृश्यते तत्र कोर्स् पेज् मध्ये जालपुटे टेलिग्राम् गणे न अस्मि अस्तु भगिनि धन्यवादः भवती अखिला भगिनी किल भवती टेलिग्राम् मध्ये अस्ति ऐ मीन् सामान्यतः अस्ति वा टेलिग्राम् मध्ये नास्मि तत्
it will be uploaded in one or two days. Chintanasti, aham tatra jala pute tatra tataha pratum prayatnam karomi. Chintanasti, dhanyavad. अस्तु अन्य केपि प्रश्नः सन्ति वा भगिनी रेकॉर्डिंग्स अपि यदा अंतर्जाले इफ दे कुड पुट इट इट विल हेल्प हां तदेव अहम् उक्तवती भगिनी सा उक्तवती बोर्ड मीटिंग्स अस्ति अस्मिन् इन द फुल वीक अस्ति इति ता बिजी अस्ति इति हम उक्तवती ता भगिनी उक्तवती तो प्रायः अस्मि वीकेंड मध्ये प्रायः आरोप्यते अस्तु अस्तु Now because for us this these classes are very good in 1 hour you are capturing the entire synopsis in not even 1 hour in 15 minutes so it's like a good revision for us vadami suchyami ta tesh sauktavati in the full this full week they are having board meeting in Vyoma so she is like fully tied up there That's the reason. So I'll tell her. धन्यवाद येनाक्षर समाम्नायम अधिगम्य महेश्वरात् कृत्नम व्याकरणम प्रोक्तम तस्मै पाणिनेय नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीय प्रवेशाय लघु सिद्धान्तकौमुदीम् अस्तु अग्रिमसप्ताहे अग्रिम गुरुवासरे अष्टमाध्यायस्य यावत्पर्यन्तं भगिनी कृतवती तस्य पुनरावर्तनं कृत्वा तस्य अभ्यासं कुर्मः द नेक्स्ट दट् फ्रैडे भगिनी सेड् टेण्टेटिव्लि शी विल् बि अप्लोडिङ्ग् द नेक्स्ट् The further new lesson, the video for the new lesson. So that is the Padeva Danim plan. So, Dhanyavadaha. Agrima Saptahe Milamaha. Dhanyavadaha Bhagini. Dhanyavadaha.